श्रीभगवानुवाच मय्यावेशो मनो एवं नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः एतत्सर्वम् अनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवम् संनियम् इन्द्रियं रामं सर्वत्र समबुद्धयो ते प्रब्रवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरा तेषाम् अव्यक्तं सत्त्वचेतसाम् अव्यक्ता हि गतिर्दुर्गं देहाद्भुविरभाप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्यदैव योगेन मां ध्यायन्तोपासते तेषाम् अहं समुद्धर्ता मृत्युः संसारसागरात् भवामि न चिरात् पार्थो मय्यावेशितचेतसाम् मय्येव मनो आधास्य मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतो ढं न संशयो अथो चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगिनो तातो मामिच्छन्तुं धनञ्जय अभ्यासोऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतप्पो असक्तोऽसि कर्तुं मद्योगमाश्रितो सर्वकर्म फलत्यागं तत् कुरु यतात्मवान् श्रेयो हि ज्ञानाभ्यासात् ज्ञानात् ध्यानात्